ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಪಿತೃಪಕ್ಷದಲ್ಲಿ ಮಂತ್ರಗಳನ್ನು ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅಧಿಕ ಫಲ ಲಭಿಸುತ್ತದೆ. ಈ ಮಂಗಳವಾರ ನಾವು ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ವನದುರ್ಗಾ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಅತ್ಯಂತ ಶ್ರದ್ಧೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಪಿತೃರ ಆಶೀರ್ವಾದ ಮತ್ತು ವನದುರ್ಗಾ ತಾಯಿಯ ಆಶೀರ್ವಾದ ಲಭಿಸುತ್ತದೆ. ಸರ್ವ ತಾಪತ್ರಯಗಳು ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ರಾಹುದೋಷ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಮಂಗಳವಾರ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮೃತ್ಯುಕಂಟಕವು ಕೂಡ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಚರ್ಮ ರೋಗದಿಂದ ತುರಿಕೆಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಸ್ವಲ್ಪ ಹಾಗಲಕಾಯಿಯ ತುಂಡನ್ನು ಜಜ್ಜಿಕೊಂಡು ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿ. ಇದಕ್ಕೆ ಕಾಲು ಚಮಚ ಅರಶಿನವನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಮತ್ತೆ ಪುನಃ ಜಜ್ಜಿಕೊಳ್ಳಿ. ನಂತರ ಇದಕ್ಕೆ ಸ್ವಲ್ಪ ಗೋಮೂತ್ರವನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಅರೆದು ತುರಿಕೆ ಇರುವ ಜಾಗಕ್ಕೆ ಹಚ್ಚಿ. ಹೀಗೆ ಪ್ರತಿದಿನ ಮಾಡಿದರೆ ತುರಿಕೆಯು ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಓಂ ಶ್ರೀ ವನದುರ್ಗಾಯೈ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. दुर्गां भगवतीं ध्यायेन्मूलमन्त्राधिदेवतां वाणीं लक्ष्मीं महादेवीं महामायां विचिन्तयेत्। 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 दुर्गां भगवतीं ध्यायेन्मूलमन्त्राधिदेवतां वाणीं। लक्ष्मीं महादेवीं महामायां विचिन्तयेत्। दुर्गां भगवतीं ध्यायेन्मूलमन्त्रादिदेवतां वाणीं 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 लक्ष्मीं महादेवीं महामायां विचिन्तयेत्।